ॐ श्रौत्रार्हन्ति चणिरुण्णैर्महर्षिभिरहर्दिवन्तोऽष्टो यमानोऽप्यगुणो विभुर्विजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उणादिप्रकरणस्य प्रथमं पादं पठन्तः स्मः। अस्य प्रथमस्य पादस्य पञ्चमः पाठः गतपाठः प्रवृत्तः। अत्र सर्वादौ अस्माभिः मद्गुरादयश्च इति विगतपाठे आरब्धस्य सूत्रस्य तत्र उदाहरणान्तराणि अपि दृष्टानि। तत्र विगतपाठे तु मद्गुः इत्येव पठितमासीत्। गतपाठे तत्र कर्बुरम् इति श्वेतरक्षसोः अर्थे पठितं। ततः बन्धुर इति शब्दद्वयं तत्र उक्तं बध्नादेः खर्जूरादित्वात् ऊरोपि इति। ततः कोकतेर्कुकुवा इति कोकतेर्कुक्च इति वार्तिकं पठितं। कुकुरः इति रूपद्वयं तत्र साधितं। ततः असेरुरन् इति अग्रे सूत्रं पठितम्। अत्र नाम अस इति धातोः क्षेपणार्थकात् उरन् इति प्रत्ययः भवति। असुरः इति रूपम् अस्माभिः साधितम्। प्रज्ञाद्यणि सति आसुरः इति स्वार्थयणि सति आसुरः इत्यपि भवति इति ग्रन्थे मूले एव उक्तम्। ततः मसेश्च इति सूत्रं पठितं। मसि परिणामे इति धातोः उरन् प्रत्यये सति तत्र मसूरा इति रूपद्वयं भवति। मसेरूरन् इति अग्रे वक्ष्यते, तेन ऊरनि सति तु मसूरा इति भवति, अन्यथा मसूरा इति भवति। तस्य अर्थाः दृष्टाः विविधकोशान् पुरस्कृत्य मूले ये उक्ताः। ततः शावशेराप्तौ इति सूत्रं पठितं। शु इत्यस्मात् तत्र आप्तौ गम्यमानायाम् अशुं व्याप्तौ इति धातोः उरन् प्रत्ययः भवति। तत्र श्वशुरः इति प्रयोगः अत्र साधितः। दम्पत्योः पिता श्वशुरः। ततः अग्रे सूत्रं पठितम्। अविमह्योष्टिशच् प्रत्ययविधायकम्। अत्र अविशः महिषः इति रूपद्वयं साधितं। ततः अमेर्दीर्घश्च इति अग्रे पठितम्। आमगत्यादौ इत्यस्मात् धातोः टिशच प्रत्ययः भवति। आमिषम् इति रूपं साधितम् मांसादिषु अर्थेषु। ततः रुहेर्वृद्धिश्च इति अग्रे सूत्रं पठितम्। रुह बीजजन्मनि प्रादुर्भावे चेत् धातोः टिशच इति प्रत्ययः भवति। रौहिषं मृगविशेषार्थे इदं रूपं साधितं। ततः तवेरणिद्वा इति पठितं। तव् इति सौत्रात् धातोः तत्र टिशच् इति प्रत्ययः भवति विकल्पेन। अतः तत्र ताविषः इति रूपं साधितं। स्त्रियां ताविषि ताविषि इति उभयथा अपि भवति इत्युक्तम्। ततः बलम् इत्यपि अर्थः तविष इति शब्दस्य पठितः। ततः नै व्यथेः इति अग्रिमं सूत्रं पठितं। नै उपपदे व्यथवहे सञ्चरणे इति धातोः टिशचि तत्र उदाहरणं साधितम्। अव्यथिषः इति पुल्लिङ्गे अव्यथिषी इति
धरार्थे धरित्र्यर्थे च भवति इति मूले उक्तं। ततः किलेर्बुक्चा इति किरश्वैत्ये क्रीडनयोः श्वैत्यक्रीडनयोः अर्थयोः विद्यमानात् धातोः टिषचि तत्र किल्बिषम् इति रूपं साधितं। तदनन्तरं तत्र ईषि मदि मुदि खिदि छिदि भिदि मन्दि चन्दि तिमि मिहि मुहि मुचि रुचि रुधि बन्धि शुषिभ्यः किरच इति सूत्रम् अस्माभिः पठितं। तत्र प्रकृते इष्यादयः ये पठिताः धातवः एतेभ्यः किरच् इति प्रत्ययः भवति। क्रमशः तत्र अस्माभिः ईशिरः मदिरा मुदिरः खिदिरः छिदिरः भिदिरं मन्दिरं मन्दिरा इति विभवति इत्युक्तं। चन्दिरौ तिमिरं मिहिरः मुहिरः मुचिरः रुचिरं रुधिरं बधिरः शुशिरं शुशिरम् इत्यादीनि उदाहरणानि अस्य सूत्रस्य दृष्टानि। तदनन्तरम् अस्माभिः अशेर्णित् इति सूत्रं पठितम्। आशिरो वह्निरसः इति तत्र उदाहरणं दृष्टं। क्षन्तव्यं, वह्निरक्षसोः अर्थयोः इदम् उदाहरणं दृष्टं। ततः अग्रे अस्माभिः अजिरशिशिरशिथिलस्थिर स्थविरखदिराः इत्यनेन सूत्रेण अजिरादिशब्दानां निपातनं दृष्टं। तत्र अजेर्विभावाभावः निपात्यते अजिरम् अङ्गणं तथा शिशिरम् इति साधितं शिथिलम् इति साधितं निश्चलं स्थिरम् इति साधितं स्फिरम् इति साधितं स्थविरः खदिरः शिबिरं शिबिरम् इत्यत्र उक्तं बाहुलकात् शीङः बुकः ह्रस्वत्वं च इमानि रूपाणि साधितानि। ततः अग्रे सूत्रम् अस्माभिः आरब्धं। सलिकल्यनि महिभटिभण्डि षण्डि पिण्डि तुण्डि कूकि भूभ्य इलच् एभ्यः धातुभ्यः इलच् इति प्रत्ययः भवति। तर्हि तत्र शलधातोः सलिलं कलिधातोः कलिलं अनधातोः अनिलः इति च प्रयोगः अस्माभिः गते पाठे पठितः साधितः। तत्र गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थं प्रवृत्ताः। तत्र सलिकल्यनि महि शलगतौ कलिसङ्ख्याने अनप्राणने महपूजायां भटिपरिभाषणे मडिकल्याणे षडिरुजायां पिडिसङ्घाते तुडितोडने कुक आदाने भूसत्तायां सलिलमिति सलतीति सलिलमिति निम्नप्रदेशमिति शेषः जलस्य निम्नगत्वादिति भावः सलिलं कमलं जलमित्यमरः कलिलमिति कलिलं गहन् समे इत्यमरः अनिलो वायुः इति एतावत् पर्यन्तं व्याख्याभागं च वयं गते पाठे पठितवन्तः। अधुना अयम् अस्मत्क्रमे पञ्चमः पाठः उणादिप्रकरणस्य प्रथमस्य पादस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे उणादिप्रकरणस्यास्य प्रथमपादस्य षष्ठः पाठः आरब्धः भवति। तत्र गतपाठे आरब्धे सूत्रे सलिकल्यनि इति सूत्रे अग्रिमं धातुमादाय अग्रिमम् उदाहरणं वयं पश्यामः। महपूजायाम् इति धातोः सलिकल्यनि इत्यादि सूत्रद्वारा इलच् इति प्रत्ययः भवति। यथा वयं जानीमः इलचः इल इति अवशिष्यते। मह इल महिला अदन्तत्वात् टाप्
महिला इति सिद्ध्यति। व्याख्याता कथयति पूज्येत्यर्थः। यथा महपूजायाम् इति किल, तत्र धातुः वर्तते, अतः। सम्यक्। मूले कथयति, व्याख्यातात् मूलं प्रति आदौ अवतरणिकां निबध्नन् कथयति, ननु कथं महेलेति इलचि महिला इत्यस्य साधनात् इत्यतः आह पृषोदरादित्वात् इति इकारस्य गुणः इति भावः। मूले उक्तं खलु पृषोदरादित्वान् महेलापि, नाम तत्र स्त्री इत्येतस्मिन् अर्थे महिला इति शब्दः तु भवत्येव, तत्र तु क्लेशः नास्ति, परन्तु महेला इत्यपि प्रयोगः दृश्यते भोः। तत्र नार्यर्थे एव कोशादिषु उक्तं वर्तते। तर्हि चेत् प्रकृते किं कर्तव्यम्? इलचः यः इकारः वर्तते तस्य गुणः एकारः पृषोदरादिगणे महेलशब्दस्य पाठसामर्थ्यात् कर्तव्यः। अतः महेल दन्तलक्षणटापि महेला इत्यपि रूपं भवति। सम्यक्। व्याख्याता कथयति तथा च श्रीहर्षः परमहेलारतोऽपि अपारदारिकः इति। तत्र श्रीहर्षकाव्ये प्रयोगः दृश्यते। इति प्रायुङ्क्ता नाम इति सः प्रयोगं कृतवान् इति भावः। अग्रे वदति परस्य महेला स्त्री तस्यां रतोऽपि अपारदारिकः इति विरोधाभासालङ्कारः। परस्य महिला या वर्तते स्त्री, तस्यां रतः कश्चन वर्तते, तर्हि सः अपारदारिकः कथं भवितुमर्हति? पारदारिकः एव खलु भवति इति विरोधाभासः वर्तते। काव्येषु भवन्ति खलु विरोधाभास, अलङ्काराः भवन्ति खलु काव्ये। विरोधाभासालङ्कारः कविभिः काव्यसौन्दर्यवर्धनाय अथवा प्रयोजनविशेषं पुरस्कृत्य प्रयुज्यते। अतः तथा श्रीहर्षप्रयोगे अपि वर्तते इति भावः। परिहारमपि कथयति परमा उत्कृष्टा हेला क्रीडा तस्यां रतः इति विरोधपरिहारः। एवं खलु परम हेला नाम तत्र परम इति शब्दः भिन्नः अस्ति भोः, हेला इति शब्दः भिन्नः वर्तते, क्रीडार्थकः। तत्र महेला शब्दे एव नास्ति इति भावः। नाम इति विरोधपरिहारः, नाम श्लेषः अत्र श्लेषेण अत्र अर्थः कर्तुं शक्यः, परन्तु श्लेषे अपि नाम श्लेषोपि एकः अलङ्कारविशेषः। तत्र श्लेषे अपि किं भवति नाम यदि तु प्रकृते परस्य महेला इति अर्थः स्वीक्रियते तदा विरोधाभासः भवति, परन्तु परमा उत्कृष्टा हेला क्रीडा तस्यां रतः इति एवम् अर्थं स्वीकुर्मः तर्हि विरोधपरिहारः भवति। तथा चेत् महेला इति शब्दप्रसङ्गः न भवति। सम्यक्। परन्तु स्त्र्यर्थे महेल इति शब्दः प्रयुज्यते। तत्र कोशं पश्यामः यदि शब्दकल्पद्रुमे नलोदयग्रन्थस्य उदाहरणं ददाति। समुद्रमहेला अभिस्फुरितगुणाभिः ततस् स्मरमहेलाभिः श्रीः प्रवरमहेलाभिः तथैव युवपङ्क्तिभिः परमहेलाभिः इति तत्र प्रयोगाः सन्ति इति कोशकारः अपि कथयन्तः सन्ति। परन्तु लोके वस्तुतः महिला इति शब्दस्य एव आधिक्येन तत्र श्रवणं भवति। महेला इति
तथा श्रवणं नास्ति, परन्तु प्रयोगः अस्ति। व्याख्याता कथयति कुटकौटिल्ये इत्यस्य अनुपादानादाः बाहुलकादिति क्वास्ति अयं विचारः अग्रे आगमिष्यति। ततः पूर्वमस्माभिः अन्यानि उदाहरणानि द्रष्टव्यानि सन्ति। सूत्रे भडि इति धातुः पठितः खलु, तद्विषये कथयति। भडिति सौत्रो धातुः भड सः सौत्रः धातुः वर्तते। भडि परिभाषणे इति कथयन् अस्ति तत्र व्याख्याता। धातुपाठं पश्यामश्चेत् सत्यम्, अयं धातुः न दृश्यते तत्र, अतः सौत्रः धातुः स्वीक्रियते। भडिलौ शूरसेवकौ, भडशब्दात् इलचि भडिल इति शब्दः सिद्धः भवति। तस्य कः अर्थः? शूरः इत्येकः अर्थः। अपरः अर्थः सेवकः इति च। अग्रे तत्र भडि कल्याणार्थकः इदित धातुः अपि अस्ति, यस्य भण्डि एवं रीत्या सूत्रे निर्देशः कृतः वर्तते। तत्र कथयति भण्डिलो दूतः कल्याणञ्च। भण्ड नाम इदित्वानुमागमः भवति, दूतः इति अर्थः तत्र भवति कल्याणी, कल्याणार्थोऽपि भवति। तर्हि पूर्वं नाम भडधातुः यः अस्ति सः किम् इदित् नास्ति वा इति चेत् न, तस्य इकानिर्देशः अस्ति सूत्रे इति भावः। अतः तत्र नुमागमः न भवति, अन्यथा भण्डिलौ इति भवति स्म तत्रापि। भण्डिल इत्येव भवति स्म, तत्र भडिल इत्येव, अत्र तु भण्डिलः इति। तदनन्तरं षडिरुजायाम् इति इदित धातुः षण्डि इति नुमसहितः इकानिर्दिष्टः सूत्रे, यथा भण्डि इति तद्वत्। इलचि षण्डिल इति रूपं सिद्धं भवति, विभक्तिकार्ये कृते षण्डिलः इति जायते। ततः पीडिसङ्घाते इदित् अस्ति, पिण्डि इति एवं रीत्या नुमा अपि च इकानिर्दिष्टः अस्ति अयं धातुः सूत्रे। पिण्डिलः गणकः, गणकस्य अर्थे पिण्डिलशब्दः प्रयुज्यते। अग्रे तुण्डि इत्युक्तं खलु, तुडि तोडने इति धातुः भवति, तत्र नुमागमः तुण्डधातोः इलचि तुण्डिलः इति प्रयोगः भवति। ततः कुक आदाने इति धातुः, कुकि इति इकानिर्दिष्टः अस्ति खलु, सः आदानार्थकः भवति धातुः। अतः तत्र कोकिलः, कुक इल लघुपदगुणः भवति, कोकिलः इति रूपं सिद्धं भवति। भविलो भव्यः, भूभ्यः, भूधातुः सत्तार्थकः अस्ति खलु, अतः भव्यः भविलः अपि भवति इति भावः। एवं खलु। तत्र भूधातुः अकर्मकः, अकर्मकेभ्यः कृत्यप्रत्ययश्चेत् तर्हि तु भावे एव भवति। एवं खलु। तर्हि भव्यः इति प्रयोगः प्रकृते कथं सिद्ध्यति इति द्रष्टव्यम्। भव्यगेयप्रवचनीयोपस्थानीय इति सूत्रद्वारा तत्र अस्माभिः पठितं खलु, कर्तर्यपि क्वचित् भवति इति तद् द्रष्टव्यं, निपात्यते तत्र। तत्र इलच् इति प्रत्यये सति क्षन्तव्यः, इलचेव इलच भविलः इत्यपि प्रयोगः भवति इति। सम्यक् इति अयं कश्चन विशेषः अस्मिन् उदाहरणे भवति। इदानीम् अग्रे कुटकौटिल्ये इत्यस्य अनुपादानादाः बाहुलकादिति, नाम तत्र प्रयोगः साधनीयः अस्ति कुटिल इति। एवं खलु।
परन्तु तस्य तु उपादानं उपादानं नाम ग्रहणं न कृतं। क्व न कृतम् इति चेत् सूत्रे न कृतम्। इलचि प्रत्ययविधाय सूत्रे न कृतम्। अतः बाहुलकात्, तत्र मूले उक्तं खलु, बाहुलकात् कुटिलः, अनादयो बहुलम् इत्यस्ति खलु। अतः यस्य ग्रहणं न कृतं तस्मादपि इलचि प्रयोगं पुरस्कृत्य इलचि कुटिल इति रूपं सिद्धं भवति। सम्यक्। कूटकौटिल्ये इति अस्तु, परन्तु प्रकृते कुट् इत्यस्मात् इलचि, कुक् इत्यस्मात् इलचि कोकिल इतिवत् लघुपदगुणः कुतः न वा? किं कथयति गाङ्कुटादिभ्यो ण्यणिनित् इति चेत् तत्र गाङादेशात् कुटादिभ्यश्च परे अण्णितः प्रत्ययाः ङितः स्युः इति। प्रकृते अयं धातुः इलचिति अण्णित् एव अस्ति खलु। अतः प्रकृते अस्य ङितवदभावः गाङ्कुटादिभ्यो ङिति इत्यनेन जायते। ङिति च इत्यनेन गुणस्य लघुपदगुणस्य निषेधः प्रवर्तते इति अत्र चिन्तनीयमिति चिन्तयामि। अस्तु, अग्रिमं सूत्रम् अधुना अस्माभिः पठनीयं वर्तते। तत्र व्याख्याता कथयति, मूले व्याख्यायां च सूत्रं दृश्यते, कमेः पश्च इत्यस्ति। समीचीनं। प्रकृते कमेः इति पञ्चम्यन्तं भवति पदम्, पः इति प्रथमान्तं, च इति तु अव्ययपदं भवति। सम्यक्। तत्र सलिकलित्यादिसूत्रात् इलच् इति अनुवर्तते। सूत्रार्थः व्याख्यात्र उच्यमानः अस्ति, कमुकान्तौ इत्यस्मात् इलच् स्यात्, तत्संयोगेन धातोः पकारः अन्तादेशः भवति। कपिल इति रूपं। सम्यक्। कम् इल पकारान्तादेशः, कप्पु इल कपिल विभक्तिकार्ये कृते कपिलः इति सिद्ध्यति। मुनिविशेषः वर्णभेदः वा व्याख्याता कथयति, कपिला रेणुकायाञ्च, नाम स्त्रीत्व विवक्षायां टाप् भविष्यति, शिंशपा गोविशेषयोः पुण्डरीककरिण्यां स्त्री वर्णभेदे त्रिलिङ्गकम्। सम्यक्। नानले वासुदेवे च मुनिभेदे च कुक्कुरे इति मेदिनीकोशे एवञ्च अर्थाः तत्र दृश्यन्ते। सम्यक्। ततः अग्रे अग्रिमं सूत्रं मूले व्याख्यायां च दृश्यते, गुपादिभ्यः कित् इति। सम्यक्। तत्र गुपादयः केचन धातवः, गुप आदिः येषान्ते गुपादयः, प्रथमविभक्ते बहुवचनान्तं भवति, बहुव्रीहि अत्र भवति, कित् इति प्रथमान्तं भवति। प्रकृते सलिकलि इत्यादि सूत्रद्वारा इति सूत्रतः इलच् इति अनुवर्तते। व्याख्याता कथयति, गुपूरक्षणे तिजनिशाने गुहसंवरणे एते गुपादयः, एभ्यः इलच् इति प्रत्ययः भवति। सः च कित्, नाम सः इलच् च कित् भवति इति भावः। सम्यक्। अग्रे कथयति, कित्वान्न लघुपदगुणः इति उच्यते। उदाहरणानि द्रष्टव्यानि। गुपिलो राजा, व्याख्याता किं कथयति, गुपिलः तिजिलः गुहिलः, उदाहरणानि कथयति तावदेव। गुपिलः राजः, गुपधातोः इलच्, इलचः कित्वं भवति, अतः लघुपदगुणः न भवति, गुपिलः इति सिद्ध्यति।
तिजिलो निशाकरः। तर्हि इलचि तिज धातोः इलचः कित्वात् लघुवतुगुणः न भवति। तिजिलो नाम निशाकरः। गुह धातुः गुह संवरण इत्यस्य खलु, तत्र इलचि गुहिला इति, अत्रापि लघुपदगुणः न भवति इति भावः। सम्यक्। एवमेव अन्येपि गुपादयः यदि धातवः वर्तन्ते ततः एतानि उदाहरणानि द्रष्टुं शक्नुमः। पूजिलः, शुशिलः, एवं खलु। तत्र गुपूरक्षणे इति किल धातुः पठ्यते अस्माभिः धातुपाठे। ततः आरभ्य एते धातवः प्रकृते परिगणिताः वर्तन्ते। भ्वादिगणे सह धातुः भवति। ततः यद्यपि अग्रे तु बहवः धातवः वर्तन्ते, परन्तु अत्र प्रकृते उणादिषु पठिते अस्मिन् सूत्रे, नाम गुपादिगणे कति धातवः निवेष्टव्याः इत्येतस्मिन् विषये तु नोच्यमानं वर्तते। प्रयोगं दृष्ट्वैव अत्र केचन धातवः पठिताः। तत्त्वबोधिन्यां किमपि उक्तं वा इति पश्यामः। गुपूरक्षणे तिजनिशाने गुः संवरणे एते एव अत्र गृहीताः वर्तन्ते। इतः अग्रे तत्र गुपादयः कुतः न गृह्यन्ते इत्येतस्मिन् विषये नोक्तं। प्रायः प्रयोगं लक्ष्यीकृत्यैव एतादृशः निर्णयः अत्र कृतः वा इति भाति। अस्तु, वस्तुतः सम्यगेव इत्थमेव अत्र निर्णेतव्यमिति अहं चिन्तयामि। भवतु, ततः अग्रे कः विशेषः अस्ति इति पश्यामः। गुह धातौ गुहिलं वनम् इति साधितं खलु। अस्तु, अग्रे सूत्रं दृश्यते अधुना मूले व्याख्यायाञ्च। मिथिलादयश्च इति अस्ति। मिथिला आदिः येषान्ते मिथिलादयः, बहुव्रीहिः भवति। च इति अव्ययम्। इलचः अत्र सम्बन्धः भवति। तत्र व्याख्याता कथयति मिथिलादयः इलच प्रत्ययान्ताः निपात्यन्ते इति कथयति। तत्र मूले कथयति मथ्यन्ते अत्र रिपवः, रिपूणां मथनम् एव क्रियते इति मिथिला नगरी इति। एवं पथिलः पथिकः इत्यपि साधितं वर्तते। पथिकः इति अस्माभिः पथः श्कन् इत्यादिषु अपि साधितः किल। अस्तु, पश्यामः। व्याख्याता कथयति मिथिलादयश्च इलच् प्रत्ययानि भवति। अस्तु, मिथिला इत्यत्र मन्थविलोडन इत्यस्मात् इलचि तस्य कित्वात् अनुनासिकलोपः अत्र इकारः निपात्यते। पथे गतौ इत्यस्मात् पथिलः इति रूपम्। सम्यक्। पथिकः इत्यत्र तु इलच् नास्ति। तत्र अस्माभिः पथिल इति प्रयोगः अष्टाध्याय्यां साधितः तत्र इति स्मर्यते। पथः श्कन् इति सूत्रेण तु श्कन् इति प्रत्ययः विहितः। एवं खलु। सत्यं, पथिक इति प्रयोगः तत्र साधितः एव खलु। पन्थानं गच्छति इति पथिकः। पथिनशब्दात् द्वितीयासमर्थात् गच्छति इत्यस्मिन् अर्थे श्कन् इति प्रत्ययः भवति। एवं खलु। अतः प्रकृते पथिकशब्दस्य कथने ग्रन्थकारस्य स्वारस्यं किम् अस्ति इति तु प्रकृते चिन्तनीयं स्यात्। समीचीनम्। अस्तु, अग्रे पश्यामः।
अथवा प्रयोगः नाम पथिकः अपि भवति अष्टाध्याय्यां पूर्वं पठितः वर्तते इति स्मारणाय वा इत्यपि द्रष्टव्यम्। अस्तु, तर्हि अत्रापि अस्मिन् गणे अपि निश्चिता सङ्ख्या शब्दानां न उक्ता, नाम प्रयोगं दृष्ट्वैव शिष्टप्रयोगं दृष्ट्वैव अत्रापि मिथिलादयः निर्णेतव्याः स्युः इति सद्यः भवतु। सम्यक्। इदानीम् अग्रे वयम् एरक् इति प्रत्ययविधायकं सूत्रं पठामः। तत्र व्याख्याता इङ्गितं करोति पतिकठिकुठि। मूले पश्यामश्चेत् तत्र सूत्रं दृश्यते पतिकठिकुठिगडिगुडिदंशिभ्य एरक् इति। एते धातवः अत्र पठिताः वर्तन्ते, नाम पथ्यादीनाम् अत्र पञ्चमीविभक्तेः बहुवचनं वर्तते प्रथमे पदे। पथ्यादीनाम् इतरेतरयोगद्वन्द्वे सति एरक् इति प्रथमान्तं भवति। तत्र व्याख्याता कथयति, पश्यन्तु। पत्लु गतौ कठकृच्छ्रजीवने कुठिकृच्छ्रजीवने ततश्च अग्रे कथयति गडसेचने गुडरक्षायां दंशदशने येषां द्वन्द्वात् पञ्चमी एभ्यः एरक् भवति इति उच्यते। एवं खलु, एरक् स्यात् इति। उदाहरणानि क्रमशः द्रष्टव्यानि। षड्धातवः सूत्रे सन्ति एते पत्यादयः। अस्तु, व्याख्याता पतेरः कठेरः कुठेरः। एरक् कित् वर्तते खलु, कथयति पतेरः पक्षी गन्ता च इति मूले उक्तं खलु। पक्ष्यर्थे अपि प्रयुज्यते, गन्त्रर्थे अपि प्रयुज्यते इति तु पतधातुः। अपरः धातुः कः इति चेत् कठकृच्छ्रजीवने इति पठितः खलु व्याख्यायां। तस्मात् एरचि कठेरः कृच्छ्रजीवी इत्युक्तं। सम्यक्। अग्रे धातुः अस्ति कुठिकृच्छ्रजीवने, सोऽपि कृच्छ्रजीवनार्थकः। तत्र कुठि इति धातोः एरक् इति प्रत्ययः, अतः कुठेरः इति रूपं साध्यते वा न वा। तद् पति कठिकुठि इत्यादिना तत्र एरक् प्रत्ययः भवति। तत्र प्रकृते इदित्वा तत्र कुठि इति धातु इदित् वर्तते, अतः इदित्वान्नुं प्राप्तः भवति। तदेव व्याख्याता कथयन् अस्ति, ननु कुठिधातोः इदित्वात् इदितोनुं धातु इति नुं स्यात्, अतः बाहुलकादिति। बाहुलकात् नुं न, नाम नुमागमः अत्र न भवत्येव इति भावः। अग्रे धातुः अस्ति गडसेचने, ततः गडेरो मेघः। एवं खलु, गडेर् इति रूपमपि सिद्ध्यति। अग्रे धातुः पठितः गुडरक्षायां, गुडेरो गुडकः इत्यस्ति, नाम रक्षकः इति भावः। ततः दंशधातोः धातुः पठितः खलु दंशदर्शने, दंशेरः हिंस्रः, कश्चन हिंस्रः प्राणी यः कोऽपि सिंहादिः सर्पादिः सः दंशेरः इति भवति। सम्यक्। इति अयमेव विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रं पठामः। मूले व्याख्यायाञ्च कुम्भेर्नलोपश्च इत्यस्ति सूत्रम्। तत्र कुम्भेः इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं। नलोपः इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनं। च इति अव्ययं भवति। एवं खलु। अग्रे गते कुबि आच्छादने इत्यस्मात् एरक् इति। नाम प्रकृते निपात्यते, नैव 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 कुबि आच्छादने इति तु वर्तते, एरक् इति वर्तते। नलोपश्च इति कथयति, कुबेर् इति रूपं
इदित्वात् प्रकृते नुम् प्राप्तः भवति, तस्य च लोपः भवति। पूर्वं तु कुठेर् इत्यत्र बाहुलकादित्युक्तम्, अत्र तु विधानमेव न लोपस्य क्रियमाणं वर्तते। सम्यक्। अतः कुब एरक् कुबेरः इति रूपं सिद्धं भवति। यतः एरकः एरा इति अवशिष्यते इति वयं जानीमः। अग्रिमं सूत्रम् अधुना पश्यामः। षष्टितमं सूत्रं भवति शदेस्तचा इत्यस्ति। एरकनुवर्तते, शदेः इति पञ्चम्यन्तं, त इति लुप्तप्रथमाकं च इति अव्ययम्। कोऽर्थः कथयति व्याख्याता? शद्ल शातने इत्यस्मात् एरक् स्यात्। तकारश्च अन्तादेशः। शतेर् इति रूपं शतेरः शत्रुः इत्यस्ति। अतीव विशिष्टाः शब्दाः अस्माभिः अत्र उणादिषु पठ्यमानाः वर्तन्ते। समीचीनं। शतेरः इति सिद्ध्यति। अस्तु, अग्रे सूत्रं मूलेरादयः इत्यस्ति। मूलेरादयः, मूलेरः आदौ येषान्ते मूलेरादयः वर्तन्ते इति भावः। सूत्रे एकमेव पदं भवति, प्रथमबहुवचनान्तं, बहुव्रीहिः च अत्र समासः भवति। प्रकृते एरक् इति लभ्यते। एरगन्ताः निपात्यन्ते इति कथयति व्याख्याता। मूलेर इति मूलप्रतिष्ठायाम् इत्यस्मात् एरक्, नाम मूलप्रतिष्ठायाम् इति धातुः भवति, तस्मात् एरकी प्रकृते सत्यम्, एरकी मूलेराः इति प्रयोगः सिद्ध्यति। मूलेपि उक्तं खलु, एरगन्ताः निपात्यन्ते। मूलेरः नाम कोऽर्थः? जटा। मूले उक्तं खलु, मूलेरः जटा। गुधेरः गोप्ता, कथयति गुधपरिवेष्टनेन इति धातोः एरक् इति भावः। गुहेरः लोहघातकः, गुः संवरणे इति। एवं खलु, लोहस्य उपरि आघातम् अथवा घातं करोति यः सः लोहघातकः, अथवा लोहेन घातं करोति इत्यपि भवितुमर्हति। प्रयोगाः द्रष्टव्याः, कथं, कस्मिन् सन्दर्भे, केन, कस्मिन् अर्थे प्रयुक्ताः वर्तन्ते इति। मुहेरो मूर्खः मुहवैचित्ये व्याख्याता कथयति। तस्मात् एरकी मुहेर इति शब्दः सिद्धः भवति। मुहेरः इति तत्र जायते। एवं खलु इति अत्र चिताः केचन शब्दाः वाङ्मये दृश्यन्ते। ते अस्मिन् गणे एरगन्ताः पठनीयाः, तेषां निपातनम् अत्र द्रष्टव्यम् इति भावः। सम्यक्। अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायां च सूत्रे दृश्यते कबेरो तच्पश्च इति। कबेः इति तत्र पञ्चम्यन्तं भवति पदम्। ओतच् इति प्रथमान्तं, पः इति अपि प्रथमान्तं, च इति अव्ययं भवति। तत्र व्याख्याता कथयति, नाम इदानीम् अत्र प्रत्ययान्तरम् आरब्धम्। ओतच् इति अस्ति अत्र, कथयति कबेरोतच् पश्चेत् छेदः। सूत्रार्थं कथयन् अस्ति व्याख्याता। कब्रुवर्णे इत्यस्मात् ओतच् स्यात् पकारान्तादेशः च। प्रत्ययः लक्ष्यं किमस्ति? कपोतः, पक्षिविशेषः। कपोतः स्यात् चित्रकण्ठे पारावत विहङ्गयोः इति मेदिनी। सम्यक्। कब् वर्णार्थकात् ओतच्, ओत, कब् ओत, बकारस्य पकारादेशः। कप ओत, कपोता विभक्तिकार्ये कृते कपोतः इति सिद्ध्यति रूपम्। अग्रे अष्टाध्यायी पठनवेलायाम्, अर्थात् कौमुदी पठनवेलायां
विशिष्य तत्र उदितश्च भवति इत्यादि रूपचर्चावेलायाम् इदं सूत्रमस्माभिः असकृतश्रुतं वर्तते यदग्रे आगच्छदस्ति। भातेर्डवतुः इत्यस्ति। तत्र भातेः इति पञ्चम्यन्तं भवति, श्लिपानिर्देशः वर्तते। डवतुः इति प्रथमान्तं, भिन्नः प्रत्ययः एषः डवतु इति। व्याख्याता कथयति भातेः इति भादीप्तौ इत्यस्य स्थिपानिर्देशः। सम्यक्। भाति इति भवान्, सम्यक्। डवतु इत्यस्य वत् इति अवशिष्यते, एवं खलु। अतः भा वत् वत् डवतु अस्ति, डित् अस्ति इति कृत्वा डित्तु सामर्थ्यात् भस्यापि टेरलोपः इत्यनेन भः इत्यत्र विद्यमानस्य शब्दः कः साधनीयः? भवति इति शब्दः लब्धव्यः खलु। तर्हि भातेः डवतुः इत्यवस्थायां प्रकृते भा डवतु इत्यस्य सत्यं सत्यं सम्यगेव, डवतु इत्येतस्य वत् इति न अवत् इति अवशिष्यते खलु। डवत् डकारस्य इति संज्ञायाः उकारस्य च इति संज्ञानन्तरम् अवत् इति अवशिष्यते खलु। अतः टेः इत्यनेन लोपः भवति सूत्र तत्र भा इत्यत्र आकारस्य लोपः भवति। भ अवत् भवत्, ततः भवति इत्येतस्मात् सुप्रत्यये परतः विभक्तिकार्ये कृते भवान् इति रूपं सिद्धं भवति। सा च प्रक्रिया शब्दाधिकारे अस्माभिः सविस्तरं पठितैव। उक्तं सर्वनामशब्दोऽयं नाम सर्वादिगणे पठितः, एवं खलु इति। भवान् भवन्तौ भवन्तः, भवति भवत्यौ भवत्यः, भवत् भवती भवन्ति इत्यादीनि रूपाणि अत्र भवन्ति। एतावान् विशेषः अस्मिन् वर्तते। इदानीम् अग्रिमं सूत्रं पठामः। मूले व्याख्यायां च सूत्रं दृश्यते। कठिचकिभ्यामोरन् इति। तत्र कठिश्च चकिश्च, कठिचकी ताभ्यां तौ कठिचकी ताभ्यां कठिचकिभ्याम् इतरेतरयोगद्वन्द्वः भवति। ओरन् इति विधीयमानं प्रथमान्तं भवति, कठिचकिभ्याम् इति पञ्चम्यन्तं भवति, ओरन् इति प्रथमान्तं। तद् व्याख्याता कथयति कठकृच्छ्रजीवने चकतृप्तौ आभ्याम् ओरन् प्रत्ययः स्यात्, कठोरचकोर इति रूपं। तर्हि कठ ओरन्, ओरनः ओर इति अवशिष्यते। नित्करणं तु स्वरार्थम्। अतः कठि कठ ओर कठोर, चक ओर चकोर विभक्तिकार्ये कृते कठोरः चकोरः इति रूपद्वयं तत्र लभ्यते। सम्यक्। ततः इदानीम् अग्रिमं सूत्रं पठामः। मूले व्याख्यायां च सूत्रं दृश्यते। किशोरादयश्च इत्यस्ति। सम्यक्। किशोरादयः इति प्रथमा बहुवचनान्तं, च इति अव्ययपदं। किशोरः आदिः येषां ते किशोरादयः इति तत्र बहुव्रीहिः उच्यते। समीचीनम्। अग्रे कथयति एते ओरन् प्रत्ययान्ता निपात्यन्ते इति। किशोरादिगणे पठिताः। अत्रापि तथैव शब्दानां संख्या प्रयोगं लक्ष्यीकृत्यैव। किं पूर्वस्य इति मूले पश्यन्तु। किं पूर्वस्य शृणातेष्टिलोपः, किमोऽन्त्यलोपः निपात्यते क्व किशोरः इत्यत्र, एवं खलु। तर्हि तत्र किं शब्दः अस्ति, किं शब्दः उपपदत्वेन स्वीक्रियते, ततः शृ धातुः किं शृ ओर, तर्हि किमः मकारस्य लोपः, श्रु इत्यत्र टी लोपत्वेन ऋवर्णस्य लोपः, किंशु ओर किन्
कीश् ओर किशोर इति सिद्ध्यति वा न वा? तद् व्याख्याता कथने किं पूर्वस्य ऋ हिंसायाम् इति धातोः ओरन् तस्मिन् परिषणाते ष्टिलोपः किं शब्दान्तस्य मकारस्य लोपश्च निपात्यते इत्यर्थः। मूले किमुक्तं किशोरोश्वशावः अवस्थाविशेषो भवति खलु अयं शब्दः, अवस्थाविशेषार्थे अपि प्रयुज्यते खलु। अश्वस्य एव तत्र शावः अर्थात् शावकः नाम तस्य अपत्यं स एव किशोरः इति तु न भवति खलु। अवस्थाविशेषार्थे अपि प्रयुज्यते, परन्तु तद्विषये सद्यः चर्चा नास्ति, कदाचित् अग्रे प्रकारान्तरेण क्रियेत, पश्यामः। अग्रे सहोरः अपरः शब्दः अत्र सहोरः इति। सहोरः साधु व्याख्याता कथयति शः मर्षणे इत्यस्मात् निपातितं। सः धातोः ओरन्नन्तः निपातितः सहोर इति। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रं पठामः। व्याख्याता इङ्गितं करोति कपिगडि। मूले पश्यामश्चेत् कपिगडिगण्डिकटिपटिभ्यः कोलच् इति। इदानीं प्रत्ययः परिवर्तितः, कोलच् प्रत्ययः अस्ति एवं खलु। तत्र कपिगडिगण्डिकटिपटिभ्यः इति पञ्चमी विभक्तेः बहुवचनं भवति। कोलच् इति विधीयमानं प्रथमान्तं भवति। सम्यक्। तत्र इतरेतरयोगद्वन्द्वत्वेन एते धातवः ये पठिताः सन्ति तान् सार्थं परिचाययति व्याख्याता कथयति। कपिचलने, गडसेचने, कडिवदनैकदेशे, कटेवर्षावर्णयोः, पटगतौ येषां द्वन्द्वात् पञ्चमी एवं खलु। अग्रे कथयति एभ्यः कोलच् प्रत्ययः भवति। सम्यक्। कपोलः, गडोलः, गण्डोलः, कटोलः, पटोलः पटोलः इत्यपि अस्ति इति इमानि रूपाणि भवन्ति। आं तर्हि तत्र कपिचलने इति धातोः ओलचि कपोलः मूले अस्ति खलु। ओल इति अवशिष्यते खलु प्रत्ययस्य। चित्करणं तु स्वरार्थं। ततः गडधातोः गडोलः, गडिधातोः नुमागमः भवति तत्र गण्डोलः। अपि च कटधातोः कटोलः, तत्र मूले उच्यते कपोलः इति तु ज्ञायते खलु, गण्डस्थलविशेषः। गडोलगण्डोलौ गुडकपर्यायौ, गुडकशब्दः पूर्वं पठितः खलु, रक्षकः इति। अपि च ततः कटोलः कटुः, कटोर्थे कटोलशब्दः प्रयुज्यते। पट इति धातुः गत्यर्थकः, तस्मात् पटोलः इति साधितम् एवं खलु। अग्रे व्याख्याता कथयति, परन्तु ततः पूर्वं कश्चन विचारः अत्र कृतः अस्ति खलु कपोल इत्यत्र। कपीति निर्देशान्नलोपः एवं खलु। व्याख्याते ननु कपिचलने इत्यस्य इदित्वान्नं स्यादित्यतः कपिति निर्देशादिति। न कम्पीति निर्देशे कर्तव्ये, न लोपकरणपूर्वकं निर्देशः न लोपविवक्षार्थं भवति इति भावः। अन्यथा कम्पीति पठेत् इति भावः। गडि इत्यत्रापि तथैव अवगन्तव्यं यदि सः इदित् अस्ति धातुः तर्हि, परन्तु इदित् नास्ति, यतः गडसेचने इत्यस्ति, इका निर्देशः तस्य वर्तते इति तर्हि चिन्तनीयम्। एवं खलु एते शब्दाः सिद्धाः भवन्ति। धातोः अर्थमादाय ओलजन्तानाम् येषाम् अर्थः अपि निर्णीतुं शक्यते। विशेषार्थः, रूढः अर्थः कश्चन यदि, तदर्थं तु कोशाः द्रष्टव्याः। सम्यक्। अग्रे आम्, मीनाते रूरन् इत्यस्ति।
सूत्रं व्याख्याया मूले व्याख्यायाञ्च मीनातेः इति पञ्चम्यन्तं भवति, ऊरन् इति प्रथमान्तं भवति। तत्र मीन नाम मीयहिंसायाम् इति धातोः ऊरन् इति प्रत्ययः भवति। मयूरः इति साध्यते। तर्हि मी ऊर व्याख्यातः गुणे अयादेशः नाम सार्वधातुकार्धातुद्योतनेन गुणः मे ऊर अयादेशः केन एचोयवायवः इत्यनेन मय ऊर मयूर इति रूपं सम्यक्। तावानेव विशेषः अत्र वर्तते। अग्रे सूत्रं वर्तते अष्टषष्टं सूत्रम् अग्रे वर्तते, अथवा अष्टषष्टितमं सूत्रं वर्तते। आम् स्यन्देः सम्प्रसारणञ्च इत्यस्ति मूले व्याख्यायाञ्च। स्यन्देः इति पञ्चम्यन्तं सम्प्रसारणं, स्यन्देः इति सम्प्रसारणपक्षे षष्ट्यन्ततामपि भजते। सम्प्रसारणम् इति प्रथमान्तं च इति अव्ययम्। प्रकृते ऊरन् इति अनुवर्तते। व्याख्यातः कथयति स्यन्दु प्रस्रवणे इत्यस्मात् ऊरन् प्रत्ययः भवति। प्रकृतिभूतस्य स्यन्दु इत्यस्य सम्प्रसारणञ्च भवति। सिन्दूरमिति रूपम्। तर्हि स्यन्द् ऊरन् ऊर स्यन्द् ऊर सम्प्रसारणं पूर्वरूपं सिन्द ऊर सिन्दूर विभक्तिकार्ये सिन्दूरम् इति सिद्ध्यति। व्याख्यातः कथयति सिन्दूरस्तरुभेदे स्यात् सिन्दूरं रक्तचूर्णके इति मेदिनीकोशे इत्थं तत्र शब्दस्य पर्यायशब्दाः दृश्यन्ते। सिन्दूरशब्दस्य इति भावः अर्थः दृश्यते इति अयं विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमधुना पठामः। अग्रिमसूत्रं प्रति इङ्गितं करोति व्याख्याता सितनिगमि इति। अस्तु, मूले सूत्रं पठामः। तत्र सितनिगमिमसि सच्यविधाञ् कृषिभ्यः तुन्। अत्र सितनिगमिमसि सच्यविधाञ् कृषिभ्यः इति पञ्चम्यन्तं पदं भवति। तुन् इति प्रथमान्तं भवति। तुन् प्रत्ययविधानम् एतेन सूत्रेण करिष्यते। प्रथमे सूत्रे येषाम् इतरेतरयोगद्वन्द्वः वर्तते तान् धातून् पठति व्याख्याता अर्थसहितान्। सि इत्यनेन शीयबन्धने, तन् इत्यनेन तनुविस्तारे, ततः गम् इत्यनेन गम्लुगतौ, मसि इत्यनेन मसी परिणामे, सचि इत्यनेन सचसमवाये, अवि इत्यनेन अवरक्षणे, धाय इत्यनेन डुधाय धारणपोषणयोः, कृषि इत्यनेन कृषि इत्यस्ति खलु मूले। प्रायः कृषि इति न स्यात्, कृष इति स्यात् खलु। सत्यं, तत्र उकारः लुप्तः वर्तते मम पुस्तके, अतः तत्र भवन्तः योजयन्तु इति। यदि अस्ति भवतां पुस्तके तर्हि तु क्लेशो नास्ति। अस्तु, कृष आक्रोशे येषां द्वन्द्वात् पञ्चमी इति कथयति व्याख्याता। एभ्यस्तुन् प्रत्ययो भवति इत्यर्थः, कर्तृर्थे। तुनि परतः तत्र यथा यथं गुणादीनि कार्याणि द्रष्टव्यानि। सम्यक्। तर्हि कथयति सिनोतीति सेतुः, सि धातुः तुन् प्रत्ययः लघुपदगुणः, अपि च लघुपदगुणे सति सिद्धं खलु। सेतु विभक्तिकार्ये कृते सेतुः इति जायते। तत्र व्याख्याता कथयति ननु इडागमः स्यात्। सि धातुः सेट् इति कृत्वा आह इत्यतः तितुत्रेति नेड् इति। इदं सूत्रम् अस्माभिः पूर्वकृदन्तप्रकरणे पठितं भवन्तः स्मरेयुः। तितुत्रतथ सिसु सर्गसेषु च, एवं खलु। तदेव मूले उक्तं तितुत्रथ इति नेट्
यथा तु इति कृद्रूपः प्रत्ययः परतः वर्तते खलु, तुनः यः अवशिष्टः वर्तते इति कृत्वा समीचीनम् इति प्रथमम् इदम् उदाहरणमत्र सिद्धम्। द्वितीयः धातुः अस्ति तनु, विस्तारार्थकः। तन् इति इका निर्दिष्टः मूले च, अतः तन्न इति धातोः प्रकृते तुन् इति प्रत्ययः। तन्न तुन्, तन्न तु नकारस्य अनुस्वारः परसवर्णत्वात् पुनः नकारः एव लभ्यते, तन्तुः इति जायते। सम्यक्। ततः गमधातोः तुनि गन्तुः, गम्लु गतु, गमि एवं निर्देशः कृतः खलु। अन्मकारस्य अनुस्वारः परसवर्णत्वेन नकारः लभ्यते, गन्तुः इति भवति। मसी इति धातुः पठितः खलु, परिणामार्थकः। तस्य मस्तु दधिमण्डम् एवं खलु। दधिमण्डं नाम तदेव तक्र विशेषः अत्र विवक्षितः वर्तते, तस्य मस्तु इति नामपि भवति एवं खलु। नपुंसकलिङ्गे तद् प्रयुज्यते। मम ग्रामस्य समीपस्थग्रामे एकः तत्र तक्षा नाम काष्ठस्य कार्यं करोति यः सः, शूद्रवर्णोद्भवः, तस्य नाम मस्तु इति आसीत्। अतः तत् मया स्मर्यमाणः अस्ति अधुना, परन्तु अत्र तु अर्थभेदः अस्ति। परन्तु नाम कथं लोके अपभ्रंशभाषास्वपि तत्र तादृशाः शब्दाः लभ्यन्ते ये संस्कृत शब्दस्वरूपम् इव भजन्ते, परन्तु लोके तु अर्थभेदः भवति, अत्र तु भिन्नः अर्थः। अस्तु, तर्हि तस्य कृते वक्तुं शक्नुमः, मस्तुः मस्तु पीत्वा एवं खलु आनन्दः आनन्दितः जातः इति। अस्तु, विनोदाय उक्तम्। अस्तु, अग्रे धातुः स च समवाये, ततः सच्यते इति सक्तुः इति पठितम्। सम्यक्। तत्र स च चकारस्य कुत्वं भविष्यति, चोहुकुः, अतः सक्तु, सक्तु विभक्तिकार्ये सक्तुः इति। व्याख्याता अग्रे कथयति अर्धर्चादिः, नाम सक्तुः इति शब्दः अर्धर्चादिगणे वर्तते, अतः अर्धर्चादयः तु पुल्लिङ्गे अपि भवन्ति, अतः पुल्लिङ्गम् अपि अत्र अस्ति, नपुंसकलिङ्गे अपि स्यात् नाम, एवं खलु। अग्रे कथयति व्याख्याता अवरक्षणे इत्यस्मात् तुनि औ तु इति अस्ति खलु। आह ज्वरत्वरेत्यूठी एवं खलु। तत्र ज्वरतोरश्रीव्यविमवामवधायाश्च इति सूत्रं पठितं भवन्तः स्मरेयुः। सम्यक्। अवतु इति स्थिते वकारस्य सम्प्रसारणे उकारे गुणे औतु ओतु इति रूपम्। सम्यक्। ओतुः इति कस्मिन् अर्थः कः भवति चेत् बिडालः इति अर्थः भवति, मार्जालो वा। अस्तु, मार्जारो वा। अस्तु, अग्रे मतान्तरे आह, तत्र बाहुलकादिति तद् मूलप्रश्नः। तत्र क्ङित्यनुवर्तते, क्व ज्वरत्वर इति मते तु बाहुलकात् क्ङित् इति अनुवर्तते चेत् तर्हि तु तुनः कित्वं नास्ति खलु, क्ङित्वं नास्ति खलु। तथा चेत् बाहुलकात् प्रकृते सम्प्रसारणं भवति इति भावः। सम्यक्। ओतुर्बिडालः इति उदाहरणं साधितम्। सम्यक्। ततः सूत्रे धा धातुः दृश्यते, तस्मात् तुनि धातुः इति रूपं सिद्धं भवति। धातुशब्दः अस्माभिः असङ्ख्यपर्यायेषु उच्चारितः स्यात्, पठितः स्यात्, तत्र एषा व्यवस्था अस्ति। सम्यक्। लुधाय धातु, लुधाय धारणे इति धातुः, तुनि धातुः इति सिद्ध्यति। क्रूशधातुः अन्त्यः वर्तते, एवं खलु, आक्रोशार्थकः। तत्र व्याख्याता क्रोष्टुशब्दात् सुप्रत्यये त्रिजुतक्रोष्टुः इत्यस्य प्रवृत्तेराह
क्रोष्टा एवं खलु। क्रुश इति धातोः त्रिच तत्र तुन् प्रत्ययः प्रकृतसूत्रेण भवति। अस्माभिः क्रोशशब्दस्य चिन्तनवेलायाम् इदं पठितमासीत् खलु। सितनिगमि मसि सच्य विधाय कृषिभ्यस्तुन् इति। अतः क्रोष्टु क्रोशतु ब्रश्चित्यादिन षकारस्य षत्वं ष्टुत्वं क्रोष्टु इति जायते, परन्तु त्रिजुतभावः न त्रिजुत् क्रोष्टु इत्यनेन त्रिजुतभावः सति क्रोष्टा क्रोष्टारु क्रोष्टार इत्यादीनि रूपाणि भवन्ति इति एतावान् विशेषः प्रकृते भवति। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र उणादिप्रकरणस्य प्रथमपादस्यास्य उणादिषु प्रथमस्य पादस्यास्य षष्ठः एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।